श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 54 सर्गः। बलस्य च निघातेन अंगदस्य जयेन च राक्षसः क्रोधमाविष्टः वज्रदंष्ट्रो महाबलः। स विस्फार्य धनुर्घोरम् शक्राशनिसमस्वनम् वानराणाम् अनीकानि प्राकिरत् शरवृष्टिभिः। राक्षसाश्चापि मुख्यास्ते रथेषु समवस्थिताः नानाप्रहरणाः शूराः प्रायुध्यन्त तदारणे। वानराणां तु शूराये सर्वे ते प्लवगर्षभाः आयुध्यन्त शिलाहस्ताः समवेताः समन्ततः। तत्रायुधसहस्राणि तस्मिन्नायोधने भृशम् राक्षसाः कपिमुख्येषु पातयाञ्चक्रिरे तदा। वानराश्चापि रक्षस्सु गिरीन् वृक्षान् महाशिलाः प्रवीराः पातयामासुः मत्तवारणसन्निभाः। शूराणां युध्यमानानां समरेष्वनिवर्तिनां तद्राक्षसगणानां च सुयुद्धं समवर्तत। प्रभिन्नशिरसः केचित् भिन्नैः पादैश्च बाहुभिः शस्त्रैरर्दितदेहास्तु रुधिरेण समुक्षिताः। हरयो राक्षसाश्चैव सेरते गां समाश्रिताः कङ्कगृध्रवलैराढ्याः गोमायुगणसङ्कुलाः। कबन्धानि समुत्पेतुः भीरूणां भीषणानि वै भुजपाणिशिरश्छिन्नाः छिन्नकायाश्च भूतले। वानरा राक्षसाश्चापि निपेतुस्तत्र वैरणे ततो वानरसैन्येन हन्यमानं निशाचरम् प्राभज्यत बलं सर्वं वज्रदंष्ट्रस्य पश्यतः राक्षसान् भयवित्रस्तान् हन्यमानान् प्लवङ्गमैः दृष्ट्वा सरोषतां राक्षः वज्रदंष्ट्रः प्रतापवान् प्रविवेश धनुष्पाणिः त्रासयन् हरिवाहिनीं शरैर्विदारयामास कङ्कपत्रैरजिह्मगैः। बिभेदवानरांस्तत्र सप्ताष्टौ नवपञ्च च विव्याध परमक्रुद्धः वज्रदंष्ट्रः प्रतापवान्। त्रस्ताः सर्वे हरिगणाः शरैः संकृत्तकन्धराः अंगदं सम्प्रधावन्ति प्रजापतिमिव प्रजाः। ततो हरिगणान् भग्नान् दृष्ट्वा वालिसुतस्तदा क्रोधेन वज्रदंष्ट्रं तम् उदीक्षन्तम् उदैक्षत। वज्रदंष्ट्रोऽङ्गदश्चोभौ संगतौ हरिराक्षसौ चेरतुः परमक्रुद्धौ हरिमत्तगजाविव। ततः शरसहस्रेण
वालिपुत्रं महाबलः जघानमर्मदेशेषु मातङ्गमिव तोमरैः रुधिरोक्षितसर्वाङ्गः वालिसूनुर्महाबलः चिक्षेप वज्रदंष्ट्राय वृक्षं भीमपराक्रमः दृष्ट्वा पतन्तं तं वृक्षम् असम्भ्रान्तश्च राक्षसः चिच्छेद बहुधा सोऽपि निकृत्तः पतितो भुवि तं दृष्ट्वा वज्रदंष्ट्रस्य विक्रमं प्लवगर्षभः प्रगृह्य विपुलं शैलं चिक्षेप च ननाद च समापतन्तं तं दृष्ट्वा रथादाप्लुत्य वीर्यवान् गदापाणिरसम्भ्रान्तः पृथिव्यां समतिष्ठत साङ्गदेन गदा क्षिप्ता गत्वा तु रणमूर्धनि सचक्रकोबरं साश्वं प्रममाथ रथं तदा ततोऽन्यं गिरिमाक्षिप्य विपुलं द्रुमभूषितं वज्रदंष्ट्रस्य शिरसि पातयामास सोऽङ्गदः अभवच्छोणितोद्गारी वज्रदंष्ट्रः समूर्च्छितः मुहूर्तम् अभवन्मूढः गदाम् आलिङ्ग्य निःश्वसन् स लब्धसंज्ञो गदया वालिपुत्रम् अवस्थितं जघान परमक्रुद्धः वक्षोदेशे निशाचरः गदां त्यक्त्वा ततस्तत्र मुष्टियुद्धम् अवर्तत अन्योन्यं जघ्नतुस्तत्र तावुभौ हरिराक्षसौ रुधिरोद्गारिणौ तौ तु प्रहारैर्जनितश्रमौ बभूवतुः सुविक्रान्तौ अङ्गारकबुधाविव ततः परमतेजस्वी अङ्गदः कपिकुञ्जरः उत्पाट्य वृक्षं स्थितवान् बहुपुष्पफलाञ्चितम् जग्राह चार्षभं चर्म खड्गं च विपुलं शुभं किङ्किणीजालसञ्छन्नं चर्मणा च परिष्कृतम् विचित्रांश्चेरतुर्मार्गान् ऋषितौ कपिराक्षसौ जघ्नतुश्च तदान्योन्यं निर्दयं जयकाङ्क्षिणौ व्रणैः सास्रैरशोभेतां पुष्पिताविव किंशुकौ युध्यमानौ परिश्रान्तौ जानुभ्याम् अवनीं गतौ निमेषान्तरमात्रेण अङ्गदः कपिकुञ्जरः उदतिष्ठत दीप्ताक्षः दण्डाहतैवोरगः निर्मलेन सुधौतेन खड्गेनास्य महच्छिरः जघान वज्रदंष्ट्रस्य वालिसूनुर्महाबलः रुधिरोक्षितगात्रस्य बभूव पतितं द्विधा सरोषपरिवृत्ताक्षं शुभं खड्गहतं शिरः वज्रदंष्ट्रं हतं दृष्ट्वा राक्षसा भयमोहिताः त्रस्ताः प्रत्यपतन् लङ्कां वध्यमानाः प्लवङ्गमैः
विषण्णवदना दीनाः ह्रिया किञ्चिदवाङ्मुखाः निहत्यतं वज्रधरप्रभावः सवालिसूनुः कपिसैन्यमध्ये जगामहर्षं महितो महाबलः सहस्रनेत्रस्त्रिदशैरिवावृतः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 54 सर्गः।